गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। अयम् उत्पन्नम् आहारपिण्डम् अन्नं वै तत् यत् या मूर्तिरजायत या वै मूर्तिरजायत अन्नं तत् अदनाय प्रयत्नमकार्षीत् तदेनत् सृष्टं पराङ्गित्यजिगांसत्। लोक अन्वयं पठामि। लोकपालानामर्थे सृष्टं तदेतदन्नं पराक् अद्यजिगांसत्। पराक् इत्युक्ते दूरं, पराक् इति दूरं पलायितुम् आरभत। अत्यजिगांसत् पलायितुम् आरभत तद्वाचा अजिगृक्षत्। अन्वयं मन्त्रं च उभयमपि सहैव पठामि। तत्र मंत्रम् अन्वयं तद्वाचा तदित्युक्ते तदन्नपिण्डं स आदिपुरुषः वाचा अजिगृक्षत्। तत् पलायनेच्छुम् अन्नं वाचा अजिगृक्षत्। वाचाग्रहणमित्युक्ते वाङ्मात्रेण अन्नस्य ग्रहणं कथं भवति? वाङ्मात्रेण तस्य उच्चारणमात्रं भवति। अत एव तन्न शक्नोत् वाचा ग्रहीतुं। वाङ्मात्रेण तदन्नं ग्रहीतुं न शक्नोत्, अशक्तः अभवत्। स यद्यैनत् वाचा अग्रहयिष्यत्। वाचा अग्रहयिष्यत् इत्युक्ते अन्वयं सः यदि एनत् अन्नं यदि वाचा ग्रहीतुं शक्तः अभविष्यत्। वाचा वाङ्मात्रेण इत्युक्ते उच्चारणेनैव अन्नं ग्रहीतुं यदि शक्तः अभविष्यत् तदा किमभविष्यत्? अभिव्याहृत्यैव अन्नमत्रप्स्यत्। अन्नस्य उच्चारणेनैव, अन्नस्य नामोल्लेखनमात्रेणैव तृप्तः अभविष्यत्। अन्नभक्षणफलं प्राप्तवान् स्यादिति। अन्नस्य अशनफलं तृप्तिः। सा तृप्तिः प्राप्तवान् स्यात् यदि मुखेन उच्चारणमात्रेणैव अन्नं प्राप्तं स्यात्। किन्तु न प्राप्तं तदेव उच्यते तृप्तः नाभवत्। तदन्नं प्राणेन अजिगृक्षत्। अत्र प्राणः इति घ्राणमेव। तत् प्राणेन अजिगृक्षत्। मन्त्रः ब्रूते तत् प्राणेन अजिगृक्षत्। अन्वयं सः तद् अन्नं प्राणेन अजिगृक्षत्। तन्नाशक प्राण इत्युक्ते तत्रैव लेखितव्यमासीत् अधो अलिखं। प्राणेन इति घ्राणेन, प्राणेन इति इत्यस्य अर्थः अधो अलिखं कोष्टके घ्राणेन इति तत्रैव लेखितव्यमासीत्। अग्रे तथैव करिष्ये। तत् प्राणेन इत्युक्ते घ्राणेन्द्रियेण, नासिकया घ्राणेन्द्रियेण अजिगृक्षत्। अजिगृक्षत् ग्रहीतुमैच्छत्। किन्तु तन्न शक्नोत् प्राणेन ग्रहीतुं। किन्तु घ्राणेन तत् ग्रहीतुं न शक्नोत् इत्युक्ते शक्तः नाभवत्। ग्रहीतुं शक्तः नाभवत्। किन्तु सः तदन्नं प्राणेन ग्रहीतुं न शक्नोत्। स यदि केवलम् अनन्तरवाक्यं पूर्वमन्त्रवदेव अस्ति। स यद् एनत् प्राणेन अग्रहयिष्यत्। स यदि सः मीन्स् आदिपुरुषः घ्राणेनैव, घ्राणेन इत्युक्ते आघ्राणेन, घ्राणेन इत्युक्ते तस्य गन्धस्य आघ्राणेन, आघ्राणम् इत्युक्ते गन्धस्य आघ्राणमेव, गन्धस्य आघ्राणमेव उच्यते। गन्धस्य आघ्राणेनैव यदि तृप्तः अभविष्यत् तर्हि अन्नस्य अशनमेव अनपेक्षितं स्यात्। स यद्यैनत् प्राणेन अग्रहयिष्यत् अभिप्राण्यहैव अन्नमत्रप्स्यत्। मन्त्रः अभिप्राण्यहैव अन्नमत्रप्स्यत्। अन्वये उच्यते अभिप्राण्य इत्युक्ते आघ्राय।
तदन्नम् आघ्राय एव तृप्तो अभविष्यत् किन्तु आघ्राणेन तृप्तः नाभविष्यत्। अनन्तर इन्द्रियेण पुनरपि इन्द्रियान्तरेण ग्रहीतुं प्रयतते, चक्षुषा प्रयतते। पश्य अनन्तरं मन्त्रं पश्य, पञ्चमं मन्त्रं। तच्चक्षुषा अजिगृक्षत् चक्षुषा चक्षुरिन्द्रियेण ग्रहीतुम् ऐच्छत् तन्नाशक्नोत् चक्षुषा ग्रहीतुं। चक्षुषा ग्रहणमित्युक्ते दर्शनमेव, चक्षुषा ग्रहणमिति दर्शनमेव। चक्षुरिन्द्रियेण दृष्ट्वा तथा दर्शनेन ग्रहीतुम् ऐच्छत् स यद्यैनच्चक्षुषा अग्रहयिष्यत् दृष्ट्वा हैवान्नमत्रप्स्यत्। स यदि दर्शनमात्रेणैव चक्षुषा ग्रहणे समर्थः अभवत्, यदि तत्र उच्यते यदि अभविष्यत् तदा दृष्ट्वैव अन्नम् अतृप्स्यत्। अन्नस्य दर्शनमात्रेण चक्षुषा दर्शनमात्रेणैव तृप्तः अभविष्यत् किन्तु तृप्तः नाभूत्। तेन किं ज्ञायते? दर्शनमात्रेण अन्नप्राप्तिर्न भवति, अशनस्य तृप्तिरपि न भवति। दर्शनमात्रेण अन्नप्राप्तिर्न भवति, तृप्तिरपि न जायते। अयमेव अर्थः। अनन्तर इन्द्रियेण श्रोत्रेण, तत् श्रोत्रेण मन्त्रमेव पठामः, तत्र विशेषो नास्ति। तत् श्रोत्रेण अजिगृक्षत्। श्रोत्रेण इत्युक्ते श्रवणेन। तन्नाशक्नोत् श्रोत्रेण ग्रहीतुं। श्रोत्रेण कथं गृह्णाति? श्रोत्रेण तु शृणोति, श्रोत्रेण तु शृणोति। किन्तु अन्नं श्रवणविषयः किम्? अन्नम् इति कश्चन ब्रूते, अन्नम् इति कश्चन ब्रूते, अन्नं वा यत् कश्चन आहारः, आहारपदार्थस्य नाम कश्चन व्याहरति, तस्य व्याहृतस्य नाम्नः श्रवणमात्रेण अन्नस्य ग्रहणं तृप्तिश्च जायते किम्? अन्नस्य ग्रहणं तृप्तिः उभयमपि न भवतः, उभयमपि न भवति। तत्र नाशक्नोत् श्रोत्रेण ग्रहीतुं। यद्धैनत् श्रोत्रेण अग्रहयिष्यत् श्रवणमात्रेणैव अन्नस्य ग्रहणम् अभविष्यत् तदा श्रुत्वा हैव अन्नमत्रप्स्यत्। अन्नम् इति श्रवणमात्रेण तृप्तो अभविष्यत् किन्तु तृप्तः नाभूत्। तत्त्वचा जिगृक्षत्। त्वचा कथं गृह्णाति? त्वचा तु स्पर्शज्ञानमेव भवति। अन्नस्पर्शैव यदि हस्तेन स्पृशति तथा। त्वचा अजिगृक्षत् तद् ग्रहीतुमैच्छत् तन्नाशक्नोत् त्वचा ग्रहीतुं। त्वचा इत्युक्ते स्पर्शेण ग्रहीतुं न शक्नोत्। स यद्यैनत् श्रोत्रेण अग्रहयिष्यत् श्रोत्रेण न त्वचा, यद्यैनत् त्वचा अग्रहयिष्यत् स्पर्शमात्रेणैव यदि अगृह्णात् तदा किं भवति? स्पृष्ट्वा हैव अन्नमतृप्स्यत्। अन्नस्य स्पर्शेणैव तृप्तः अभविष्यत् किन्तु तृप्तः नाभूत्। तन्मनसा अजिगृक्षत्। मनसा ग्रहीतुमैच्छत् तन्नाशक्नोत्। मनसा ग्रहीतुं न शक्नोत्। स यद्यैनन् मनसा अग्रहयिष्यत्। मनसा यदि ग्रहीतुं मनसा यदि गृहीतवान् स्यात्, यदि गृहीतं स्यात् तदा ध्यात्वा हैव अन्नमत्रप्य। मनसा चिन्तनेनैव, ध्ययि चिन्तायाम् इति धातोः रूपमस्ति। ध्ययि चिन्तायां, ध्यायति इत्युक्ते चिन्तयति, मनसा आकलयति इत्येव अर्थः। सो ध्यात्वा अन्नं ध्यात्वैव अतृप्स्यत् ಅಂದರೆ मनसा तस्य अन्नस्य ध्यानेनैव तृप्तो अभविष्यत् किन्तु तृप्तः नाभूत्। तत् शिश्नेनाजिगृक्षत्। शिश्नेन इत्युक्ते जननेन्द्रियेण। तन्नाशक्नोत् शिश्नेन ग्रहीतुं। यद्धैनत् शिश्रेण अग्रहयिष्यत्। यदि जननेन्द्रियेण ग्रहणे समर्थः स्यात् तदा किं भवतु? विसृज्य हैवमन्नमतृप्स्यत्। विसृज्य इत्युक्ते रेतः विसर्जनेनैव तृप्तो अभविष्यत्। अत्र प्रत्येकस्य इन्द्रियैः स्वस्वविषयग्रहणेन तृप्तिर्न भवति इत्येव अर्थः। प्रत्येकस्य इन्द्रियेण तेन इन्द्रियेण अन्नं ग्रहीतुं
प्रयतितं चेदपि तत् ग्रहीतुं न शक्नोति, तेन तृप्तश्च न भवति। येन केनापि इन्द्रियेण। तदेव भाष्ये किमुच्यते पठामः। भाष्यस्तु अस्य येषां मन्त्राणां सारः उच्यते इति भाति। तदेन तु अन्नं लोकपालानाम् अर्थे इत्युक्ते तेषां प्रयोजन, अर्थः इति प्रयोजनं। लोकपालानाम् अर्थे लोकपालानां प्रयोजनाय उपयोगाय, लोकपालानां प्रयोजनाय उपयोगाय अभिमुखे सृष्टं सत्, तत् सृष्टम् अभिमुखे स्थितं सत्। सृष्टम् अभिमुखे एव स्थितमासीत् अन्नं। यथा मूषकादिभिर्मार्जारादिगोचरे सन्, यथा मूषकादिमार्जारादिगोचरे सन् मम मृत्युरन्नादः इति मत्वा पराक् अंचति। तत्र प्रथममन्त्रस्य अर्थं पराक् अजिगृक्ष नो पराक् पलायत इति नोडि अत्यजिगांसत्। तदेन सृष्टमन्नं पराक् अत्यजिगांसत् इत्यवोचत्। पराक् अत्यजिगांसत् अस्य वाक्यस्य अर्थं भाष्यकारैरुच्यते यथा मूषकादिभिर्मार्जारादिगोचरे, मूषकाः मार्जाराणां दर्शनेनैव, गोचरे इत्युक्ते दृष्टिपथं गते सति, गोचरत्वम् आपन्ने सति, गोचरीभूते सति अथवा दृष्टे सति इत्यर्थः। मूषकैः मार्जारादयः यदा दृष्टाः भवन्ति तावन्मात्रेणैव ते किं मन्यन्ते? मूषकादयः मार्जारादीन् दृष्ट्वा किं मन्यन्ते? मम मृत्युरन्नादः, ಅಂದರೆ ಅಯಂ ಮಾರ್ಜಾರಃ ಮಮ ಮೃತ್ಯುಃ, ಅಯಂ ಮಾರ್ಜಾರಃ ಮೂಷಕಃ ಮನ್ಯತೆ ಮಮ ಮೃತ್ಯುಃ, ಕಥಂ ಸಹ ಮೃತ್ಯುಃ? ಸ ಮಾಂ ಮಾರಯತಿ, ಕಿಂ ಮಾರಯತಿ? ಸ अन्नादः मम भक्षणायैव मां मारयति, मां मारयित्वा माम् अश्नाति, अत एव अशनाय मां मारयति, अत एव तद्दृष्ट्वा किं मन्यते? अयं मे मृत्युः, मम मृत्युरन्नादः, मृत्युर्मे अन्नादः इति मत्वा, अयमन्नादः मम मृत्युः इति मत्वा मूषकः किं करोति? पराक् अंचति, सुदूरं पलायते, पराक् अंचति, पराङ्सत्, पराङ् इत्युक्ते दूरतः, सत् अत्रून् अतीत्य अजिगांसत्। ओहो, पराक् शब्दस्य व्युत्पत्तिरुच्यते पराक् अंचतीति पराक्, तत्र पराक् सत् इति अवगन्तव्यं। पराक् शब्दस्य पराग् पराङ्ग अत्यजिगांसत् शब्दो अस्ति। सो पराङ्ग अत्यजिगांसत् इति मूलमन्त्रे अस्ति। पराङ् शब्दस्य व्युत्पत्तिर्दीयते पराक् अंचतीति पराङ्, पराङ्सत् अत्यजिगांसत्, पराङ्सत् अत्यजिगांसत्, अजिगांसत् अत्यजिगांसत् ನಲ್ಲಿ अत्र अतिशब्दः लुप्त इति भाति। अत्रून् इति शब्दात् परम् अति इति मूलमन्त्रस्य पदं भवेदिति भाति। अति इति अहं तु ब्रैकेट् मध्ये लिखामि प्रकोष्ठे, किन्तु यथेष्टम् अन्येषाम्। अति सि अत्र पराङ् इति दूरम् इति, पराङ्सत् इति दूरतया, अत्रून् अत्यजिगांसत्, अत्रून् इत्युक्ते अन्नादान्, अन्नादान् सः अन्नपिण्डः मूर्तिः, स अन्नस्य मूर्तिः, उत्पन्ना मूर्तिः अत्रून् दृष्ट्वा कुत्र गच्छति? अतीत्य जिगांसत्। अतीत्य इति अर्थः, अति इति मूलशब्दः, अति इति मन्त्रपदं, तस्य अर्थं भाष्यकारः करोति अतीत्य इति।
इत्य इति गत्वा, इत्य इति शब्दं जानासि, एति एति गच्छति इति, इण् गतौ इति द्वितीयगणस्य धातुः इण् गतौ इति, एति गच्छति, एति इतः यन्ति, तस्य ल्यबन्तं रूपम् इत्य, तस्य ल्यबन्तं रूपम् इत्य, इत्य इत्युक्ते गत्वा, अतीत्य इत्युक्ते अतिगत्वा, अतिगत्य, अतिगत्य इत्युक्ते अतीत्य गमनम्, अति इत्युक्ते तद् न तु अधिकृत्य, तत् अतिशयेन इत्यर्थः। अतीत्य इत्युक्ते कथमुच्यते, तद् उल्लङ्घ्य इति, तद् उल्लङ्घ्य, ततः उपरि, अति इत्युक्ते उपरि, उल्लङ्घ्य इत्यादिकं। सो अतीत्य अजिगांसत्, तत् अत्रून् अतीत्य, ओहो, ऐ थिङ्क् अतिशब्दः अत्रून् अन्तर्नं न भवेत्, अत्रून् इति शब्दात् पूर्वमेव भवेत् इति भाति। ಅತಿ ಅಂದರೆ ಅತ್ರೂನತೀತ್ಯ ಇತ್ಯರ್ಥ, ಹಾಗೆ ಮಾಡಿದರೆ ಹೊಂದುತ್ತದೆ. ಏವನ್ ಲಿಖಿತೆ ಸತಿ ಅತಿಶಬ್ದಃ ಮೂಲಮಂತ್ರೆ ಅಸ್ತಿ ಯತ್ ಅತ್ಯಜಿಗಾಂಸದಿತ್ಯಸ್ತಿ. ಅತಿಶಬ್ದಃ ಅತಿ ಇತಿ ಉಪಸರ್ಗ ಪೃಥಕ್ ಕೃತ್ವಾ ತಸ್ಯ ಅರ್ಥಂ ದೀಯತೆ. ಅತಿ ಇತ್ಯಸ್ಯ ಅತೀತ್ಯ, ಕಾನತೀತ್ಯ, ಅತ್ರೂನತೀತ್ಯ, ಅತ್ರೂನತೀತ್ಯ, अत्रून् तप्पु माडिदे, अत्रून् इति दीर्घो भवेत्. तत्र दीर्घः कथं कर्तव्यः इति तदा अहं न जानामि, अधुना जानामि. दीर्घं कथं करणीयं, तदेव दीर्घ किमुच्यते, कुञ्जिका द्विः स्पृष्टव्या. द्विः स्पृष्टे सति द्विवारं स्पृष्टे सति दीर्घो भवति. तत् दीर्घं लिख, अत्रून् इति, अत्रून् अतीत्य, ಅದರಲ್ಲಿ ಹಾಕಪ್ಪ. अत्रून् अति इति उपसर्गस्य अर्थः अत्रूनतीत्य अजिगांसत्. अजिगांसत् इत्युक्ते अतिगन्तुम् ऐच्छत्. अतीत्य इति पूर्वमेव उक्तम्, अजिगांसत् इत्युक्ते गन्तुम् ऐच्छत्, अत्रैव एव एतावदेव. अतिगन्तुम् इति अतिशब्दं योजयित्वा उच्यते. अतिगन्तुम् इति अनपेक्षितं, गन्तुम् ऐच्छत् इत्येव. अजिगांसत् इत्यस्य अर्थः गन्तुम् ऐच्छत्. अतिशब्दस्य अर्थः पूर्वमेव उक्तम्. अति इत्यस्य अर्थः अत्रूनतीत्य. अत्रून् इत्युक्ते अन्नमूर्तिः, सा अन्नमूर्तिः, तस्य अत्रून् अतीत्य अजिगांसत्, गन्तुम् ऐच्छत्. गन्तुम् ऐच्छत् इति वक्तव्यं, किन्तु पूर्वमुक्तम् अतिशब्दमपि योजयित्वा अतिगन्तुम् इति योजयित्वा उक्तं स्पष्टार्थं भाष्यकारैः अतिगन्तुम् इति. नो चेत् अधिगांसत् इति शब्दस्य अर्थः गन्तुम् ऐच्छत् इत्येव वक्तव्यमासीत्. अस्य अर्थः एतावानेव. अजिगांसत् इस्य अर्थः हन्तुम् इच्छा जिगांसा. अजिगांसत् हन्तुम् ऐच्छत्. हन्तुम् इति हनधातोः अर्थः मया पूर्वमेव उक्तं, हनहिंसागत्योः. हिंसनं मारणमस्ति, गमनमप्यस्ति. उभावर्थौ स्तः हनधातोः, हन्तेर्धातोः. अतएव अतिगन्तुम् ऐच्छत्. अतीत्यगमनम् इत्युक्ते को अर्थः? अतीत्यगमनम् इत्युक्ते पलायितुम् आरभत इत्यर्थः. अतीत्यगमनम् इत्युक्ते यथा तस्य अशनाय न लभेत तथा पलायितः. यथा तस्य अशनाय न लभेत तथा पलायितः, एवमेव. अतीत्यगमनम् इत्युक्ते अन्नमतीत्य इत्युक्ते अन्नमिति भोग्यं, भोग्यभावं परित्यज्य. अतीत्य इत्युक्ते तस्य
अहं भोग्यं भवामि, सः माम् अशितुमिच्छति, तस्य अशनविषयमतीत्य, अशनविषयात् पलायित, अशनविषयो मा भूवम् इति, तस्य अशनविषयो मा भूवम् इति मत्वा पलायितः, पलायितुं प्रारभत इत्यर्थः। तम् अन्नाभिप्रायं मत्वा लोकलोकपालसङ्गातः कार्यकरणलक्षणपिण्डः प्रथमजत्वात् अन्यांश्च अन्नादान पश्यत्। तं दृष्ट्वा एवं पलायितुं प्रारब्धं दृष्ट्वा अन्नाभिप्रायं मत्वा अन्नः पलायितुमिच्छतीति तस्य अभिप्रायं ज्ञात्वा, अभिप्रायं मत्वा इत्युक्ते ओहो अयं पलायनाय इतस्ततः पश्यति, पलायितुमिच्छति इति ज्ञायते। तस्य चक्षुर्पश्य, सः इतस्ततः पश्यति, कुत्र अस्ति स्थानं द्वारं येन अहं पलाये इति चिन्तयति। सो अन्नाभिप्रायं मत्वा, अन्नाभिप्रायं किं? पलायनेच्छा, पलायनाभिप्रायः, पलायनोद्देशः एव अन्नाभिप्रायः। अन्नाभिप्रायम् इत्युक्ते अन्नस्य अभिप्रायम्, अन्नस्य पलायनोद्देशं मत्वा ज्ञात्वा, अन्नस्य पलायनोद्देशं विज्ञाय लोकलोकपालसङ्घातः कार्यकरणलक्षणपिण्डः। अत्र पिण्डः किं करोति? अन्नः दट् तस्य भक्षकः आदिपुरुषः, आदिपुरुषः किं करोति? प्रथमजः, आदिपुरुषः इत्युक्ते प्रथमजः, प्रथमजः पिण्डः हिरण्यगर्भः, आदिपुरुषः विराट् पुरुषः। सः कथमस्ति? लोकलोकपालसङ्घातः। पश्य, विराट् पुरुषः कुत्र अस्ति? विश्वरूप एव। लोकाः सन्ति, लोकपालाश्च सन्ति, एतेषां सङ्घातरूपः। सङ्घातः इत्युक्ते संहतिः, हनधातोः समुपसर्गपूर्वकस्य संहननम् इत्युक्ते संयोजनम्, अन्ते अनेक अवयवानाम् एकत्र संयुक्तरूपम् इत्यर्थः। अवयवानां संयुक्तरूपम्, अत्र पश्य, अवयवानां संयुक्तरूपम् इत्युक्ते अनेक अवयवसंयुक्तरूपं, न तु एकरूपं निरवयवम् इति नार्थः। एकरूपं निरवयवम् इति नार्थः, अनेक अवयवैः संयुक्तं रूपं सङ्घातः। यथा मनुष्यः देहादिसङ्घातः, जीवः सङ्घातः इत्युक्ते संयुक्तरूपम्, अनेकावयवानां संयुक्तरूपं। यथा देह इन्द्रिय मनसां एतेषां संयुक्तरूपमेव जीवः, अत एव जीवः देहादिसङ्घातस्य धारी इत्युच्यते। देहादिसङ्घातधारी, सङ्घातः इत्युक्ते समुदायः। घातशब्दः हनधातोः उत्पन्नः, हनधातोः संहननं, संहति, सङ्घातः, एतेषां त्रयाणाम् एक एव अर्थः। सङ्घातः, संहननं, संहतिः। सङ्घातः, संहननं, संहतिः इति। अस्तु, लोकलोकपालसङ्घातः, लोकलोकपालसङ्घातः कार्यकरणलक्षणः। लोकलोकपालानां सङ्घातरूपः कार्यकरणलक्षणः। कार्यकरणलक्षणः इत्युक्ते कार्यं शरीरं, करणम् इन्द्रियम्, इन्द्रियमित्युक्ते मनः अपि इन्द्रियमेव। अत एव करणशब्देन इन्द्रियाणि मनांसि निर्दिश्यन्ते, विवक्षन्ते। कार्यशब्देन देहः विवक्षते। अत एव जीवः कार्यकरणसङ्घातः उच्यते। कार्यकरणानां सङ्घातः इत्युक्ते देह इन्द्रियाणां सङ्घातः। देहेन्द्रियरूपः, देहेन्द्रियधारी सः कार्यकरणलक्षणः। लक्षणः इत्युक्ते तच्चिह्नः। कार्यकरणरूपलक्षणं तत्र अस्ति। लक्षणमित्युक्ते चिह्नं। कार्यकरणलक्षणः
लोकलोकपालसङ्घातः स पुनरपि कीदृशः अस्ति? पिण्डाकारो अस्ति। अत एव पिण्डः स पिण्डः किं करोति? प्रथमजत्वात् अन्यांश्च अन्नादान् अपश्यत्। अयं तु प्रथमजः पिण्डः। अयं पूर्वं किमुक्तं? प्रथमजः मूर्तिः न आदिपुरुषः एव। सो अन्यांश्च अन्नादान् अपश्यत्। अन्नादान् अपश्यत् किमर्थम्? अत्र स्पष्टं नास्ति। ओ मदतिरिक्ताः अन्येपि अन्नादाः सन्ति। अत्र विराट् पुरुष अंतर्गत विराट् पुरुषस्य अभ्यन्तरे एव सर्वे जीवाः सन्ति। कर्तृभोक्तृरूपजीवाः हिरण्यगर्भस्य अथवा विराट् रूपस्य अन्तर्भवन्त्येव। ते पृथक् तिष्ठन्ति किम्? गौणरूपप्रयोगः। सर्वेपि जीवाः विश्वरूपे अन्तर्भूताः एव। अत एव सर्वेषां कर्माणि सर्वेषां भोगाः ईश्वरस्य कर्माणि ईश्वरस्य भोगा एव भवन्ति। सर्वेषां कर्माणि ईश्वरस्यैव कर्माणि भवन्ति। कुतः? अस्माकं सर्वेषाम् इन्द्रियाणि ईश्वरस्यैव भवन्ति। अत एव अस्माभिः यद्यद् क्रियते तद् ईश्वरेण एव क्रियते इति वक्तुं शक्यम्। प्रथमजत्वात् अयम् अन्यांश्च अन्नादान् अपश्यत्। अन्ये अन्नादाः के? अन्यजीवाः कर्तृभोक्तृरूपाः जीवाः। तान् सर्वान् अयं हिरण्यगर्भः अपश्यत्। अपश्यत् इत्युक्ते कथम् अपश्यत्? सर्वेभ्यः पूर्वतनत्वात् आत्मनः अनन्तरकालीनान् सर्वान् पश्यति। यथा पिता वा पितामहो वा आत्मनः अनन्तरकाले जातान् सर्वान् पश्यति। सर्वेभ्यः पूर्वं जातः। सर्वेभ्यः पूर्वं जातत्वात् आत्मनो अनन्तरजातान् सर्वान् जानाति। येषु दिनेषु सर्वमपि वैयक्तिकरूपमेव पश्यन्ति। अत एव पूर्वतनजातः पितामहः पिता इत्यादिकं अवगणयन्ति। सर्वेपि समानाः एवं मन्यन्ते जनाः। अत एव यन्मम इष्टं तत् करिष्ये एवमेव मन्यन्ते। यन्मम इष्टं तत् करिष्ये। अस्तु, अत्र अन्यान् अन्नादान् पश्यति इत्युक्ते को अर्थः? सर्वेपि अन्ये अन्नादाः विराट् पुरुषस्य अंतर्गताः अथवा विराट् पुरुषात् अनन्तरं जाताः इत्येव अर्थः। विराट् पुरुषात् अनन्तरं जाताः विराट् पुरुषस्य अभ्यन्तराः अथवा विराट् पुरुषस्यैव परिमित अवयवाः परिच्छिन्न अवयवाः। विराट् पुरुषस्तु समष्टि अन्नादः, अन्ये च अल्पान्नादाः आत्मनि अन्तर्भूताः। अन्नादान् अपश्यत्। अत अन्यांश्च अन्नादान् दृष्ट्वा किं करोति? तदन्नं वाचा अजिगृक्षत्। भाष्यं लब्धं। तत् अन्नं वाचा। वाचा इत्युक्ते वदनव्यापारेण। वाग्व्यापारः। वाग्व्यापारः इत्युक्ते वाचा कथनं भाषणम् इत्यादिकं। वाग्व्यापारेण अजिगृक्षत् ग्रहीतुमैक्षत्। तन्वागिन्द्रियेण ग्रहीतुमैच्छत्। तत् अन्नं न शक्नोत्, समर्थो नाभवत्। कुतः? वाचा वदनक्रियया ग्रहीतुम् उपादातुं। वाचा वदनक्रियया ग्रहीतुम् उपादातुं। ग्रहणं नाम उपादानं स्वीकारः। ग्रहणं नाम उपादानम्। उपादानम् इत्युक्ते स्वीकारः। अत्र उपादानम् इति उपादानं कुत्र अस्ति? उपादानम् अल्पप्राणो भवेत् न तु उपधानम्। उपादानं स प्रथमजः शरीरी
यत् इत्यस्य अर्थः यदि। सः इत्युक्ते प्रथमपुरुषः शरीरी प्रथमजातः प्रथमपुरुषः शरीरी यदि एतद् वाचा अग्रहयिष्यत् एवं चिन्तयति स्म। यदि हि एनद् वाचा अग्रहयिष्यत् एनदन्नम् अहं वाङ्मात्रेण ग्रहीष्यामि तदा गृहीतवान् स्यात् अन्नं सर्वोऽपि लोकः तत् कार्यभूतत्वात् सर्वोऽपि लोकः विराट् पुरुषादेव जाताः। तस्य अन्तर्भूताः इत्युक्ते विराडनन्तरमेव जाताः। तत् कार्यभूतत्वात् अभिव्याहृत्य इव अन्यमपतृप्सत्। वाङ्मात्रेण अभिव्याहृत्य इत्युक्ते अभिव्याहरणमात्रेण मुखेन कथनमात्रेण तृप्तो अभविष्यत्, किन्तु अयं न तृप्तः। ओके, अस्तु। एतत् वाचा अग्रहयिष्यत् అంటే गृहीतवान् स्यात् अन्नम्। अग्रहयिष्यत् इत्युक्ते गृहीतवान् स्यात्। एतत् समापयामि। एकमेव वाक्यमस्ति। गृहीतवान् स्यात् अन्नं सर्वोऽपि लोकः तत् कार्यभूतत्वात् अभिव्याहृत्यैव अन्नं तृप्स्यतु तृप्तो अभविष्यत्, किन्तु न च इतदस्ति इत्युक्ते तृप्तः नाभवत्। अतो नाशक्नोत् वाचा ग्रहीतुम् इत्यवगच्छामः। पूर्वजोऽपि यद्यपि पूर्वजः सर्वेषां देवानां लोकपालानां जीवानां सर्वेषां पूर्वजः कः? विराट् पुरुषः, आदिपुरुषः। सो तथापि वाचा ग्रहीतुम् नाशक्नोत्। एवम् 28 भाष्यभागः समाप्तः। 19 भाष्यभागः अवशिष्टः अस्ति, तदग्रे वक्ष्यामि। ओम शान्तिः। हरिः ओम श्रीगुरुभ्यो नमः। हरिः ओम तत्सत्। अस्तु।